मुख्यरूपेण अद्य अत्र के विषयाः अस्माकं ज्ञातव्या एव। भाषा का भवति, भाषाविषये सामान्यरूपेण वदामि। राष्ट्रभाषा, यतोहि भाषया कश्चन अन्तर्भुक्तो भवति एव। राष्ट्रभाषा, राजभाषा, राज्यभाषा, शास्त्रीयभाषा, एतेषु विषयेषु अपि ज्ञातव्यमेव। भाषा इत्युक्ते का भवति, राष्ट्रभाषा इत्युक्ते का भवति, राजभाषा इत्युक्ते का भवति, राज्यभाषा इत्युक्ते का भवति, पुनश्च शास्त्रीयभाषा। अनुच्छेदे एतेषां विषये कुत्र लिखितम् अस्ति, एतेषु सर्वेषु विषयेषु एव अत्र चर्चां कुर्मः एव। पश्यन्तु, भाषा इत्युक्ते तु भवन्तः जानन्ति एव। मनुष्यः स्वस्य भावं प्रकटनार्थं यस्य माध्यमस्य यस्य सहायतां नयति सा एव भवति एव भाषा एव। इत्युक्ते अस्माकं मनसि यत् चिन्तनमस्ति तत् प्रकटयितुं यस्य माध्यमं वयं नयामः सा एव भवति भाषा। भाषाविषये यदि वदामः चेत् भाषा त्रिविधा भवति, लिखितभाषा, मौखिकभाषा, साङ्केतिकभाषा, भिन्नभिन्नम् अस्ति एव। अग्रे पश्यामः। अग्रे वयं पश्यामः चेत् अस्माकं भारतस्य संविधाने अनुच्छेदे 43+300 तः 51+300 इत्युक्ते 343 तः 351 पर्यन्तं भाषासम्पर्कीयविषये उल्लिखितः अस्ति एव। यदा भारतस्य संविधानस्य निर्माणं भवति तस्मिन् समये ये संविधाननिर्मातारः आसन् ते किं कृतवन्तः, भाषासम्पर्के एव 343 तः 351 पर्यन्तं तत्र उल्लिखितवन्तः एव। इत्युक्ते भारतस्य राजभाषा किं भवेत्, भारतस्य राष्ट्रभाषा किं भवेत्, भारतस्य राज्येषु अपि का भाषा भवेत् इत्यादि विषये तत्र उल्लिखितः अस्ति एव। 343 मध्ये प्रारम्भिकसमये किं उल्लिखितः अस्ति, हिन्दी अस्माकं राजभाषा इति। कदाचित् प्रश्नः भवितुमर्हति, हिन्दी अस्माकं राजभाषा अस्ति इति कस्मिन् अनुच्छेदे उल्लिखितः अस्ति, तत्र भवन्तः वक्तुं शक्नुवन्ति अस्माकम् अनुच्छेदस्य 343 मध्ये एव उल्लिखितः अस्ति हिन्दी अस्माकं राजभाषा अस्ति इति। पुनश्च देवनागरी लिपि अस्माकं हिन्दीभाषायां लिपि भवेत्। यथा वयं लिखामः हिन्दी क्या कर रहे हो, तो वयं कथं लिखामः, क्या के वै ए, एवं न। एतद् अस्माकं भारतस्य संविधाने उल्लिखितं नास्ति, एषा अस्माकं लिपि इति। अस्माकं लिपि क्या अस्ति, क्या इत्युक्ते एवं लेखनीयम्। अतः तत्र संविधाने एव उल्लिखितः अस्ति 343 मध्ये हिन्दी अस्माकं राजभाषा भवेत्, तत्र लिपि देवनागरी लिपि भवेत् एव। परवर्ती समये उल्लिखितः अस्ति अंग्रेजी सहायिक राजभाषा भवेत्, यतोहि तस्मिन् समये अंग्रेज सर्वकारः आसीत्, पुनश्च तेषाम् अधीने एव वयं तु शासन नाम किं शासनभारं प्राप्तवन्तः एव। ते अपि अस्माकं संविधानस्य निर्माणे सहायतां कृतवन्तः। अतः मध्ये मध्ये आवश्यकता भविष्यति इति धिया तस्मिन् समये वयं सहायिकराजभाषारूपेण 1965 पर्यन्तं पूर्णरूपेण न स्वीकृतवन्तः, केवलं 1965 पर्यन्तं वयं आङ्ग्लभाषां वयं सहायकराजभाषारूपेण स्वीकृतवन्तः। किन्तु परवर्ती समये 1965 आसीत्, केवलं नाम वयं चिन्तितवन्तः अधिकं कालं वयं न स्थापयामः इति, किन्तु तत्र केवलं वयं 18 वर्ष अस्माकं लक्ष्यमासीत् 18 वर्षात् अनन्तरं सम्पूर्णदेशे हिन्दीभाषा भविष्यति अथवा अस्माकं संविधाने सम्पूर्णम् आङ्ग्लभाषां त्यजामः इति। किन्तु समस्या एतादृशी अभवत्, एतावत् पर्यन्तम् अस्माकं राजभाषारूपेण सहायिकराजभाषारूपेण हिन्दी नाम आङ्ग्लभाषां कार्यं करोति। पश्यामः चेत् मुख्यरूपेण इदानीं करोति, केषुचित् स्थानेषु परिवर्तनं जातम्, अन्यथा इदानीमपि अनेकत्र आङ्ग्लभाषा एव प्रमुखभाषा अस्ति एव। फॉर्म फिलअप भवन्तः कुर्वन्ति, आवेदनपत्रं पूरयन्ति, अत्र सर्वं वृत्तान्तम् आङ्ग्लभाषा एव लिखितं भवति। अस्तु, किमस्ति अस्माकं मुख्यभाषा, संविधानानुसारं हिन्दी अस्माकं राजभाषा अस्ति, तत्र मुख्यलिपिः अस्ति देवनागरी लिपि, सहायिकराजभाषा अस्ति आङ्ग्लभाषा एव। कदा पर्यन्तं, 1965 पर्यन्तम् इति। परवर्ती समय अस्ति राज्यानां राजभाषा, 345 मध्ये अनुच्छेद 345 मध्ये अस्ति राज्यानां राजभाषा। नाम तत्र यथा अस्माकं स्वाधीनतायाः पूर्वमेव भाषाभित्तिकराज्यानां निर्माणम् अभवत्, अतः तत्रापि उल्लेखं कृतवन्तः हिन्दी अस्माकं देशस्य राजभाषा भविष्यति, किन्तु राज्यानां राजभाषा सा एव भविष्यति या भाषा तस्य राज्यस्य मुख्यभाषा अस्ति। यथा ओडिशा प्रदेशः अस्ति, ओडिशा प्रदेशस्य प्रमुखभाषा इत्युक्ते राजभाषा का भविष्यति, ओडिया। तद्वदेव यदि भवन्तः आन्ध्रप्रदेशं गच्छन्ति तत्र राजभाषा का भविष्यति, तेलुगु। एतेषु विषयेषु कुत्र उल्लिखितः अस्ति, संविधानस्य 345 मध्ये उल्लिखितः अस्ति। पश्चिमबङ्गं गच्छन्ति चेत् तत्र राजभाषा भविष्यति बङ्गाली इति।
पुनश्च तद्वदेव यदि अन्य कुत्रचित् गच्छन्ति तस्मिन् स्थाने अपि इत्युक्ते उत्तरप्रदेशं गच्छन्ति चेत् तत्र राजभाषा भविष्यति हिन्दी, यतोहि तत्र हिन्दीभाषीजनाः एव सन्ति। अतः राज्यानां राजभाषा विषये कुत्र उल्लिखितः अस्ति 345 मध्ये एव। परवर्ती अनुच्छेदमस्ति 355A। तत्र किम् उल्लिखितः अस्ति, राज्यानां कर्तव्यं स्थानीयभाषाभिः शिक्षाप्रदानम्। अस्माकं यद्यपि अस्माकं देशस्य भाषा प्रमुखभाषा राजभाषा हिन्दी अस्ति, यद्यपि 345 मध्ये पुनश्च उल्लिखितः अस्ति राज्यानां राजभाषा विषये, तथापि 350A मध्ये उल्लिखितः अस्ति राज्यानां कर्तव्यं भवति। यथा ओडिशाप्रदेशः अस्ति, ओडिशाप्रदेशस्य सर्वकारस्य एव कर्तव्यम् अस्ति, दायित्वम् अस्ति स्थानीयभाषाद्वारा एव शिक्षाप्रदानं। यथा ओडिशाप्रदेशे यदि वयं निवसामः, ओडिशा सर्वकारस्य प्रमुखं दायित्वम् अस्ति ओडिया भाषाद्वारा इत्युक्ते स्थानीयभाषाद्वारा यथा छात्राः शिक्षां प्राप्स्यन्ति तत् तेषां प्रमुखं दायित्वम् अस्ति। मित्राणि, एतत् भवन्तः सम्यक् रूपेण पश्यन्तु, अवगच्छन्तु। एतस्य PDF अहं समूहेषु प्रेषयामि, अतः भवन्तः चिन्ता मा कुर्वन्तु। राज्यानां कर्तव्यं किम् अस्ति, स्थानीयभाषाद्वारा शिक्षाप्रदानं। यथा छात्राः स्थानीयभाषाद्वारा शिक्षां प्राप्स्यन्ति तत् तेषां राज्यानां प्रमुखं कर्तव्यम् अस्ति एव। परवर्ती समय अस्ति राजभाषा अधिनियम 1966-67। अनेकत्र अपि 65 अपि उल्लिखितः भवति, किन्तु प्रमुखरूपेण 66-67 भवति। यथा अस्माकं तत्र लक्ष्यं किम् आसीत्, पूर्वमेव अहम् उक्तवान् एव, भारतीये धर्मनिरपेक्षराष्ट्रम् अस्ति। अत्र विविधधर्मावलम्बिनः सन्ति, भिन्नभिन्नभाषाभित्तिकजनाः सन्ति। यदि आन्ध्रप्रदेशं गच्छति तेलुगुभाषाभाषीजनाः सन्ति, यदि तमिळ्नाडु गच्छति तर्हि तमिळभाषाभाषीजनाः सन्ति, यदि केरलं गच्छन्ति तत्र केरलभाषाभाषीजनाः सन्ति, कर्णाटकं गच्छन्ति चेत् तत्र कन्नडभाषाभाषीजनाः सन्ति। भिन्नं स्थानं यदि भवन्तः गच्छन्ति तत्र भिन्नभाषाभाषीजनाः निवसन्ति एव। अतः एकत्र यदि वयं भवामः तर्हि कदापि कार्यं न सम्भवति। एकत्र यदि भवामः चेत् अस्माकं कार्यसिद्धिः भवति एव, किन्तु सर्वे स्वभाषायाः महत्त्वं पश्यन्ति, कोऽपि देशस्य विकासे न पश्यन्ति। अतः राजभाषा अधिनियम कदा आगच्छति, 1966-67 तमवर्षे एव। तस्मिन् समये एव तत्र परिवर्तनं भवति। ये राज्याः सन्ति अथवा प्रदेशाः सन्ति ते स्वस्य प्रदेशे तया भाषया एव स्वस्य राजभाषया एव कार्यं परिचालयिष्यन्ति। किन्तु यथा नाम भारते सर्वकारः अस्ति, स तु हिन्दीभाषया प्रयोगं करोति, किन्तु कर्णाटकप्रदेशः नाम कन्नडभाषया प्रयोगं करोति। इदानीं केन्द्रसर्वकारः कर्णाटकप्रदेशं प्रति एकं पत्रं प्रेषयति हिन्दीभाषया, किन्तु तस्य उत्तरं स कया भाषया प्राप्नोति, कन्नडभाषया। अतः एका समस्या आसीत्। अतः राजभाषा अधिनियम मध्ये ते किं कृतवन्तः, केन्द्रसर्वकारः हिन्दी अथवा आङ्ग्लभाषया पत्रं प्रेषयिष्यति, किन्तु प्रदेशसर्वकारः अपि तेन भाषया अथवा तया भाषया, इत्युक्ते यदि हिन्दीभाषया अथवा आङ्ग्लभाषया गच्छति चेत् हिन्दी अथवा आङ्ग्लभाषया द्वारा एव पत्रं प्रेषयिष्यति। तथैव राज्येषु अपि यथा ओडिशा सर्वकारः अस्ति, पुनश्च आन्ध्रप्रदेशसर्वकारः अस्ति, एतयोः मध्ये यत् पत्रविनिमयं भविष्यति तदपि पत्रविनिमयं हिन्दी अथवा आङ्ग्लभाषा द्वारा एव भविष्यति, न तु स्थानीयभाषाद्वारा। एवमपि ते निष्पत्तिं नीतवन्तः एव। परवर्ती समये अपि तत्रापि सामान्यरूपेण परिवर्तितवन्तः अपि। राजभाषा आयोगस्य तत्र प्रथम अध्यक्षः आसीत् बाल गंगाधर खेर। कदाचित् प्रश्नः अपि भवितुमर्हति, राजभाषा आयोगस्य प्रथम अध्यक्षः कः आसीत् इत्युक्ते बाल गंगाधर खेर इति आसीत् एव। मुख्यरूपेण तस्मिन् समये अपि ये राजभाषाः निर्णीतवन्तः तेपि निष्पत्तिं नीतवन्तः। अस्माकं राज्येषु बह्व्यः भाषाः सन्ति, अतः प्रमुखरूपेण अस्माकम् अष्टम अनुच्छेदे 22 भाषाणां विषये वर्णनं कृतवन्तः एव। यथा 22 भाषा, अत्र प्रश्नः कदाचित् भवितुमर्हति, अष्टम अनुच्छेदे कति भाषाणां विषये वर्णितः अस्ति इत्युक्ते 22 भाषाणां विषये वर्णितः अस्ति। प्रारम्भिकसमये कश्मीरी भाषा, कश्मीर प्रदेशस्य भाषा अस्ति। मूलभाषाः, इमे भाषाः मूलभाषाः सन्ति, न तु अन्यभाषातः आगताः सन्ति। कश्मीरी भाषा, सिन्धी भाषा, पंजाबी भाषा, हिंदी भाषा, बंगाली भाषा, असमिया अथवा अहमिया भाषा। इत्युक्ते सिन्धी इत्युक्ते सिन्ध प्रदेशस्य ये जनाः आसन् ते वदन्तः आसन्। इदानीम् एव सा भाषा न प्रचलिता अस्ति। परवर्ती समये पंजाबी भाषा, पंजाब प्रदेशे जनाः वदन्ति पंजाबी भाषा, तेषां भाषा भवति गुरुमुखी इति अपि। परवर्ती समये हिंदी भाषा,
मध्यप्रदेश, राजस्थान, उत्तर प्रदेश, उत्तराखंड, हिमाचल प्रदेश, हरियाणा एतेषु स्थानेषु जनाः वदन्ति हिंदी भाषा एव। बंगाली भाषा, बंगाली भाषा अस्माकं देशस्य द्वितीय सर्वबृहत्तम कथिता भाषा भवति एव। प्रारम्भिकसमये हिंदी भाषा भवति, हिंदी भाषा प्रयोगः भवति 43% छात्राः कुर्वन्ति, 43% जनाः कुर्वन्ति। तदुपरान्ते एव बंगाली भाषा प्रयोगः 9% कुर्वन्ति जनाः, 9% जनाः बंगाली भाषायाः व्यवहारं कुर्वन्ति। इत्युक्ते पश्चिमबङ्ग अस्ति, पुनश्च त्रिपुरा अस्ति, प्रदेशद्वयं भवति। इतोपि तत्र एव पूर्वभारतेषु अपि केषुचित् स्थानेषु अपि बंगाली भाषायाः प्रयोगः भवति एव। अतः अत्र बंगाली भाषा भवति द्वितीय सर्वबृहत् भारते कथिता भाषा। असमीया भाषा आसाम प्रदेशे वदन्ति, ओडिया भाषा ओडिशा प्रदेशे, गुजराती भाषा गुजरात प्रदेशे, मराठी भाषा महाराष्ट्र प्रदेशे। इत्युक्ते महाराष्ट्र मुंबई प्रदेशे, मुंबई नगरे महाराष्ट्र प्रदेशे मराठी भाषा वदन्ति। कर्नाटक प्रदेशे इत्युक्ते कर्नाटक प्रदेशे कन्नड भाषा, तेलुगु भाषा इत्युक्ते आंध्र प्रदेश पुनश्च तेलंगाना प्रदेशद्वयं तत्र तेलुगु भाषा जनाः वदन्ति। तमिल भाषा तमिलनाडु प्रदेशे तमिल भाषा, मलयालम प्रदेशे, मलयालम इत्युक्ते केरल प्रदेशस्य भाषा भवति मलयालम भाषा, मलयालम भाषा एव तदुपरान्त अस्ति। उर्दू, उर्दू अपि अस्माकं हैदराबाद इत्युक्ते केषुचित् नगरेषु वदन्ति, न तु सर्वत्र। जम्मू प्रदेशे, हैदराबाद प्रदेशे, पश्चिमबङ्ग प्रदेशे यत्र यत्र यवनानां संख्या अधिका अस्ति तत्र उर्दू भाषायाः प्रयोगः भवति। संस्कृतभाषायाः अपि प्रयोगः भवति। नेपाली भाषा अपि वदन्ति। मणिपुर प्रदेशे मणिपुरी भाषा अस्ति। कोङ्कणी इत्युक्ते कर्नाटकप्रदेशस्य केषुचित् स्थानेषु, गोवा प्रदेशे कोङ्कणी भाषा वदन्ति, सान्थाली भाषा वदन्ति, बोडो भाषा, डोगरी भाषा भवति अस्माकं जम्मू प्रदेशे। केचन जनाः डोगरी भाषा इत्युक्ते जम्मू प्रदेशस्य प्रमुखा भाषा अस्ति डोगरी भाषा। पुनश्च मैथिली भाषा, मैथिली भाषा उत्तर प्रदेशे राजस्थान प्रदेशे जनाः प्रायः वदन्ति एव। अतः अष्टम अनुच्छेदे अस्माकं 22 भाषाणां विषये एव वर्णितः भवति एव। इमे 22 भाषाः भवन्ति अस्माकं प्रदेशस्य अथवा अस्माकं राष्ट्रस्य प्रमुखः इत्युक्ते अत्यन्तमूलभाषाः। एतेषु भाषासु अन्यभाषाः विकसिताः इति तेषां मतम् आसीत् एव। किन्तु एतेषु भाषासु सर्वपुरातनभाषा अथवा शुद्धभाषा का अस्ति इत्युक्ते संस्कृतभाषा इति तत्रापि ते उल्लिखितवन्तः एव। परवर्ती प्रश्नं प्रति अग्रे पश्यामः। अग्रे अस्ति एतावत्पर्यन्तं भाषा किं ज्ञातवन्तः? राष्ट्रभाषा, राजभाषा, राज्यभाषा अभवत्। इत्युक्ते राज्यभाषाणां विषये कुत्र वर्णितः अस्ति? संविधानस्य अष्टम अनुच्छेदे एव वर्णितः अस्ति इति, अष्टम परिच्छेदे वर्णितः अस्ति। परवर्ती समये अष्टम अनुच्छेदे अस्ति। परवर्ती समये शास्त्रीयभाषाणां विषये एव पश्यामः एव। शास्त्रीयभाषा नाम यः भाषा अत्यन्त पुरातना भाषाः, अत्यंत प्राचीन भाषाः, यासां भाषाणां साहित्यपरम्परा मौलिकता अस्ति, तेषाम् अनुवादितग्रन्थाः सन्ति। एकस्मिन् समये तस्य भाषायाः अपि कथितजनाः आसन्। एतद् भवत्येव शास्त्रीयभाषायाः केचन नियमाः। अतः शास्त्रीयभाषायाः नाम प्रमाणम् आरम्भं भवति तमिळ् भाषा कृते प्रारम्भिकसमये प्राप्तं भवति एव। तमिळ् भाषा भवति प्रथमशास्त्रीयभाषा 2004 चतुरधिक-द्विसहस्रतम वर्षे एव शास्त्रीयभाषारूपेण तमिळ् भाषा प्रथमे सम्मानं प्राप्नोति। अनन्तरमेव संस्कृतं 2005 इत्युक्ते पञ्चाधिक-द्विसहस्रतम वर्षे। परवर्ती समये 2008 तम वर्षे तेलुगु पुनश्च कन्नड नाम द्राविडभाषात्रयम् अत्र भवति, तमिळ् तेलुगु कन्नड। परवर्ती समये मलयालम भाषा 2016 तम वर्षे एवं 2014 तम वर्षे ओडिया भाषा एव शास्त्रीयभाषया मान्यता प्राप्नोति एव। किं शास्त्रीयभाषा इत्युक्ते तदर्थं के नियमाः सन्ति एतदपि किञ्चित् ज्ञातव्यम्। अस्य प्रारम्भिकग्रन्थानाम् इतिहासः 1500 अथवा 2000 वर्षाणाम् अधिकपुरातनः भवेत्। एतस्य ये प्रारम्भिकग्रन्थः अस्ति, एतस्य ग्रन्थः न्यूनातिन्यूनं 1500 अथवा 2000 वर्षस्य पुरातनम्। अस्माकम् ओडिया साहित्यं 1500 इत्युक्ते 15 शताब्द्यामेव ओडिया साहित्यस्य प्रारम्भं भवति। तत्र सारलदासः एव तत्र 15 शताब्द्याः कविः आसीत् एव। तस्मिन् समये एव रामायणम्, ओडिया रामायणं, महाभारत इत्यादीनाम् आरम्भः भवति। अतः अस्य प्रारम्भिकग्रन्थानाम् इतिहासः 1500 इत्युक्ते 1500 तः 2000 2000 वर्षपर्यन्तं पुरातना भवेत् एव। अतः ओडिया भाषा अपि एतेषु सूचीषु अपि अस्ति एव, एतस्यां सूच्यामपि अस्ति एव। परवर्ती समये अस्ति
प्राचीनसाहित्यस्य ग्रन्थानां भागः भवतु यत् वदतां जनानां पीडया बहुमूल्यधरोहर मन्यते। किञ्चित् टङ्कणदोषः अस्ति। अ, एषा भाषा केवलं ग्रन्थेषु सीमिता न भवेत्, कदाचित् एषा भाषा अपि जनानां कथितभाषा स्यात्, एतदपि अत्र प्रमुखं भवति। कथितभाषा अपि भवेत् एव, केवलं पुस्तकेषु भवेत् ग्रन्थेषु भवेत् इति न, कदाचित् साहित्यम् अपि एतेषां जनानाम् इत्युक्ते कथितभाषारूपेण अपि स्यात् एव। परवर्ती समये अस्ति साहित्यिकपरम्परा मौलिकता भवेत्। साहित्यिकमौलिकता इत्युक्ते अत्र अनुवादात्मकं न भवेत्। अनेकत्र वयं पश्यामः अनुवादं भवति, किन्तु अनुवादः अत्र न भवेत् एव, मौलिकता भवेत् एव। यथा संस्कृतरामायणम् अस्ति, संस्कृतमहाभारतम् अस्ति, एतत् सर्वम् अनुवादं कस्मात् नास्ति एव। तद्वदेव साहित्यं च आधुनिकभाषासाहित्ययोः भिन्नं भवति, अतः तस्य परवर्तिरूपेषु विषमता भवितुम् अर्हति। शास्त्रीयसाहित्यम् आधुनिकसाहित्यम् इत्युक्ते शास्त्रीयलेखातः आधुनिकलेखः अपि अनुवादितः भवेत् एव, एतदपि तत्र भवितुम् अर्हति एव। अतः इमे केचन एव भवन्ति शास्त्रीयभाषायाः नियमः। प्रश्न भवितुम् अर्हति शास्त्रीयभाषा का कति शास्त्रीयभाषा सन्ति इत्युक्ते 6 शास्त्रीयभाषा सन्ति। प्रारम्भिकसमये तमिळ्भाषा, पुनश्च संस्कृतभाषा, परवर्तिसमये तेलुगु कन्नडभाषा, मलयाळं भाषा, ओडिया भाषा, एवं प्रकारेण 6 शास्त्रीयभाषाः सन्ति इति वक्तुं वयं पारयामः एव। पश्यामः चेत् 2011 जनगणनानुसारं भारते जनानां भाषा भारते 82% भाषया जनाः वार्तालापं कुर्वन्ति। यदि प्रमुखरूपेण पश्यामः चेत् भारते कति भाषाः सन्ति इत्युक्ते 82% भाषाः सन्ति एव, किन्तु तासु 82% भाषासु भारतीयभाषा कति सन्ति इत्युक्ते 63 अस्माकं भारतीयभाषाः सन्ति। तेषु क्षम्यतां, भारतीयभाषा कति सन्ति, अणभारतीयभाषा, वैदेशिकभाषा 63, अहं भारतीयभाषा इति उक्तवान् एव। 782 भाषा भवन्ति एव भारतीयभाषा, नाम भारते जनाः वार्तालापं कुर्वन्ति, किन्तु तेषु 63 भाषाः अणभारतीयभाषा इत्युक्ते वैदेशिकभाषाः। यथा अत्र आङ्ग्लभाषा भवितुम् अर्हति, अथवा इतोपि अन्यभाषायाः जापानीस् भवितुम् अर्हति, चैनीस् भवितुम् अर्हति। इमे सर्वे भाषा अणभारतीयभाषाः सन्ति एव, किन्तु तेषु 15 भाषाद्वारा वयं लिखामः इति जनगणना मध्ये ते उक्तवन्तः एव। परवर्ती अग्रे पश्यन्तु, संविधाने 22 भाषाभ्यः राजभाषया दर्जा प्राप्ता अस्ति। राजभाषया भाषा कदा प्राप्तवान् इत्युक्ते 1966-67 तमे वर्षे, एतदपि स्मरणे स्थापयन्तु। भारते एतः 22 भाषा वदतां जनानां कुलसङ्ख्या अस्ति 90%। इत्युक्ते अस्माकं ये भाषा आसन् 8 अनुसूच्यामेव 22 भाषाः, तया भाषया कति प्रतिशतं जनाः भाषणं कुर्वन्ति इत्युक्ते 90% एव। इत्युक्ते तेलुगुभाषाद्वारा कथितं जनानां संख्या भिन्ना अस्ति। एवं प्रकारेण भारतस्य 90% जनाः किं कुर्वन्ति, 22 भाषाद्वारा एव व्यवहारं कुर्वन्ति। एतेषां 22 भाषाणाम् अतिरिक्तम् आङ्ग्लभाषा अपि सहायकराजभाषा अस्ति। तथा च मिजोरां, नागालैण्ड्, मेघालय राज्येभ्यो राजभाषा अपि अस्ति। यदि पश्यामः चेत् राज्यत्रयम् अत्र उल्लिखितम् अस्ति। एकम् अस्ति नागालैण्ड्, मेघालय, पुनश्च मिजोराम्। एतेषु राज्येषु अपि एषा भाषा राजभाषारूपेण अपि अस्ति एव। इत्युक्ते अत्र प्रमुखभाषा अस्ति। प्रथमभाषा भवति आङ्ग्लभाषा। यदि भवन्तः मिजोरां गच्छन्ति, नागालैण्ड् गच्छन्ति अथवा मेघालय गच्छन्ति, तत्र किं भवति, कया भाषा पाठनं, नाम कया भाषा व्यवहारम् अधिकं भवति, अथवा तत्रत्य प्रथमभाषा का अस्ति इत्युक्ते आङ्ग्लभाषा अस्ति एव। अतः एतेषु स्थानेषु प्रथमराजभाषा अस्ति आङ्ग्लभाषा, अनन्तरं द्वितीयराजभाषा भवति हिन्दीभाषा। परवर्ती बिन्दु पश्यन्तु, भारते भारतीयविद्यालयेषु 58 भाषाः द्वारा पठनं चलति। कदाचित् प्रश्नः भवितुम् अर्हति एव, भारते कति भाषाः सन्ति, अथवा कति भाषाद्वारा, कियत् भाषाद्वारा अस्माकं पाठनं चलति इत्युक्ते 58 भाषाः सन्ति। यया भाषया अस्माकं पठनं चलति एव। भाषा यदि पश्यामः चेत् मुख्यतः त्रिविधं भवति। एकं भवति मौखिकम् इत्युक्ते भाषितभाषा, अन्यं भवति लिखितभाषा, परवर्ती समये भवति साङ्केतिकभाषा। इत्युक्ते मौखिकभाषा इत्युक्ते यद् अहं वदामि तदेव भवति मौखिकभाषा, यद् भवन्तः स्क्रीन् मध्ये पश्यन्ति सा भवति लिखितभाषा, परवर्ती समये अस्ति साङ्केतिकभाषा। सङ्केतं केवलम् अत्र दर्शनीयं भवति। यथा अग्रे हंस भवति चेत् तत्र न कोऽपि आरक्षकः वदति, अथवा तत्र न कोऽपि कुत्रचित् लिखितं भवति, तत्र अग्रे केवलं हंस इत्यस्य चिह्नं स दर्शयति। यदि
रेल् फाटकं भवति, रेलद्वारं भवति, तत्र रेलद्वारस्य चिह्नम् एकं भवति। तद्वदेव किं भवति, यतः छात्रः यदि लघुसङ्ख्यां गन्तुम् इच्छति इत्युक्ते तस्मिन् समये सः किं करोति, स्वस्थाने उत्तिष्ठति, केवलम् अङ्गुलीं दर्शयति, अनन्तरं शिक्षकः प्रेषयति हा गच्छतु इति। अतः एतत् त्रयम् अस्माकं भवति। भाषायाः रूपं त्रिविधं भवति। भाषितभाषा इत्युक्ते लिखितभाषा, मौखिकभाषा, पुनश्च साङ्केतिकभाषा। प्रारम्भिकसमये साङ्केतिकभाषायाः प्रयोगः आसीत्, अनन्तरं मौखिकं, परवर्तिसमये इदानीं यद् उपलब्धः अस्ति तद्भवति एव लिखितभाषा एव। भाषाविषये यदि पश्यामः चेत् भाषाशब्दः संस्कृतभाषायाः भास धातुतः निष्पन्नः अस्ति। पुनश्च भाव अभिव्यक्तिनिमित्तं मुख्यं साधनमस्ति भाषा। यदि पश्यामः चेत् भाषाशब्दः कस्मात् निष्पन्नः अस्ति इत्युक्ते भाषाशब्दः संस्कृतभाषायाः भास धातुतः निष्पन्नः अस्ति। भाषा इत्युक्ते तस्य अर्थं किं भवति, भाव अभिव्यक्तेः मुख्यं साधनं। भाव अभिव्यक्तिनिमित्तं मुख्यं साधनं का अस्ति, भाषा एव भवति। परवर्ती अस्ति जनानां मुख तालुआदिभ्यः। मुख इत्युक्ते जानन्ति, मुख, तालु इत्युक्ते तालु भवति, आदिभ्य उच्चारण अवयभ्यः समुच्चारितानां सार्थक ध्वनिसमुदायानां समष्टि एव भाषा भवति। भाषा इत्युक्ते का अस्ति, अस्माकं मुखं भवतु, मुखमध्ये तालु आगच्छति, कण्ठ आगच्छति, नासिका आगच्छति, दन्त आगच्छति, मूर्धा आगच्छति। एतेषु स्थानेषु अस्माकं जिह्वा यत्र यत्र स्पर्शं भूत्वा यत् उच्चारणं भवति तदेव अस्माकं किं भवति, भाषा भवति। ध्वनिसमुदायानां समष्टिः भवति भाषा। भाषाद्वारा व्यक्तित्व विकासं भवति, अत्र संशयः नास्ति। समाजे स्वतन्त्रपरिचयमपि प्राप्नोति, अत्रापि संशयः नास्ति। सामाजिकसंस्कृतेः अपि परिचयं ददाति। यथा पश्यन्तु, एकं श्लोकमपि अस्ति, किमस्ति, भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा इति। अग्रे तस्मिन् विषये चर्चां करोमि। भाषाद्वारा व्यक्तित्वस्य विकासं भवति। कथं भवति, एकम् उदाहरणं पश्यन्तु। ये उत्तमाः जनाः सन्ति तेषां भाषाशैलीम् एकवारं पश्यन्तु। ये प्रोफेसर् जनाः भवन्ति, ये शिक्षकाः भवन्ति, ये सर्वकारीयस्तरे कार्यं कुर्वन्ति, तेषां भाषाशैलीं पश्यन्तु, अथवा तेषां व्यक्तित्वं पश्यन्तु, तेषां भाषा कीदृशी अस्ति एकवारं पश्यन्तु। अन्यथा अथवा ये समाजस्य निम्नस्तरे कार्यं कुर्वन्ति, यथा सेवकाः इति वक्तुं शक्नुमः, कृषकाः इति वक्तुं शक्नुमः, तेषां भाषाशैलीं पश्यन्तु। उभयोः मध्ये सम्पूर्णरूपेण भिन्नता अस्ति एव। एतत्तु बहु दीर्घम् उदाहरणं भवति। लघु उदाहरणम् एकं पश्यन्तु। यदि भवन्तः विद्यालये महाविद्यालये यदि पठितवन्तः, तत्र एकवारं पश्यन्तु। तत्र कश्चन उत्तमशिक्षकः भवताम् अस्ति, एकः कश्चन अनुत्तमशिक्षकः भवति एव। कारणं किं तत्र इत्युक्ते तत्र यः अध्यापकः अस्ति तस्य भाषाशैली तथैव अस्ति, अतः सः शिक्षकः उत्तमशिक्षकः भवताम्। यः शिक्षकः किञ्चित् सर्वदा क्रोधितः भवति तस्य भाषाशैली भिन्नं भवति एव। भाषाद्वारा अपि वयं किं कुर्मः, समाजे स्वतन्त्रं परिचयं प्राप्नुमः। यथा पश्यन्तु, CH निमित्तं बहवः जनाः पाठयन्ति, किन्तु अत्र संस्कृत मीडियं मध्ये अधिकाधिकजनाः पश्यन्ति। तस्य कारणं किम् अस्ति, अत्र संस्कृतभाषया एव पाठयामि, अतः भाषाद्वारा अहम् एकं स्वतन्त्रं परिचयं प्राप्नोमि। यदि अहम् अपि विद्यालये एकं स्वतन्त्रपरिचयं मम अस्ति, यदा संस्कृतदिवसस्य परिपालनम् अभवत् तदा मद्कृते ते एकं प्रमुखं दायित्वं दत्तवन्तः। तस्य कारणं किम् आसीत्, नाम मुख्यवक्तारूपेण मां भाषणं दातुं ते उक्तवन्तः एव। यद्यपि मत्सदृशाः मज्येष्ठाः 5-6 शिक्षकाः तत्र आसन् एव, तथापि मत्कृते एव ते उक्तवन्तः, भवान् गत्वा तत्र मुख्यवक्तारूपेण वदतु। तस्य कारणं किं, मम स्वतन्त्रपरिचयः तत्र अस्ति, अहं संस्कृतेन भाषितुं शक्नोमि इति। अतः ते उक्तवन्तः, भवान् संस्कृतेन भाषितुं शक्नोति, अतः तत्र भवान् गत्वा भाषणं ददातु इति। सामाजिकसंस्कृतेः परिचयं ददाति। भाषा इतोपि किं करोति, सामाजिकसंस्कृति, समाजे अपि पुनश्च संस्कृतेः अपि स्वतन्त्रं परिचयं प्राप्नोति। यथा अस्माकम् ओडिया संस्कृति, ओडिशा संस्कृति ओडिया भाषाद्वारा एव जीविता अस्ति। अस्माकं जगन्नाथसंस्कृति ओडिया भाषाद्वारा एव जीविता अस्ति। सम्बलपुरी संस्कृति, सम्बलेश्वरी इत्युक्ते पश्चिम ओडिशाय संस्कृति सम्बलपुरी भाषाद्वारा एव जीविता अस्ति। अतः वक्तुं शक्नुमः, सामाजिकसंस्कृतेः परिचयम् अपि भाषा ददाति एव। परवर्ती भाषाविषये भिन्नभिन्न भाषा मनोवैज्ञानिकानाम् एव मतम् एकवारं पश्यन्तु। मनोवैज्ञानिक स्वीट् महोदय वदति, ध्वन्यात्मकशब्दे विचारणं प्रकटीकरणम् एव भाषा। ध्वन्यात्मक, ध्वनिद्वारा अस्माकं विचाराणां प्रकटनम् एव भाषा अस्ति। ध्वनिद्वारा यद् वयं प्रकाशनं कुर्मः सा एव
ध्वनिद्वारा अस्माकं विचारस्य यदा प्रकटनं भवति सा एव भवति भाषा इति। प्लाटो महोदय वदति चिन्तात्मनः निरववार्तालापः अस्ति, किन्तु यदा तदेव मुखे आयाति तदा सा भाषा भवति। प्लाटो महोदय वदति चिन्तनम् अस्माकम् आत्मनः निरववार्तालापः अस्ति। स्वयं वयं चिन्तनं कुर्मः, अहम् अग्रे संस्कृतशिक्षकः भविष्यामि, तदर्थम् अहम् आन्लैन् कक्षां स्वीकरोमि, भिन्नं भिन्नं चिन्तनमस्ति। तदेव भवति किम्, आत्मनः निरववार्तालापः, सा भवति एव भाषा। तत् किं भवति, निरववार्तालापः भवति। यदा तदेव मुखे आगच्छति तदा सा किं भवति, भाषा भवति एव। दण्डी वदति वाचामेव प्रसादायन लोकयात्रा प्रवर्तते, वाचामेव प्रसादेन लोकयात्रा प्रवर्तते। एतत् कस्य उक्तिः अस्ति, महर्षि दण्डेः एव उक्तिः अस्ति एव। संस्कृतभाषाविषये एकवारं पश्यन्तु, इतः आरम्भः भवति एव अस्माकं प्रमुखबिन्दुः एव संस्कृतभाषायाः महत्त्वं किम् अस्ति एतद् निश्चयेन ज्ञातव्यं। संस्कृतभारतस्य अथवा जगतः वा भाषासु एकतमा प्राचीनतमा भाषा। अनेकत्रापि उल्लिखितं भवति तमिळ्भाषा प्राचीनभाषा इति, किन्तु प्रकृतपक्षे यदि वयं पश्यामः संस्कृतभारतस्य अथवा समग्रसंसारस्य एकतमा प्राचीनतमा भाषा भवति एव। परवर्ती समये अस्ति भारती, सुरभारती, अमरभारती, अमरवाणी, शूरवाणी, गिर्वाणवाणी, गिर्वाणी, दैववाणी, देवभाषा, संस्कृतभाषा, दैवीभाषा इत्यादिभिः नामभिः एषा भाषा प्रसिद्धा। एषा भाषा यदि साम्प्रतिकसमये समाजे प्रतिष्ठा अस्ति अथवा प्रसिद्धा अस्ति, तस्य कारणं भवति एषा भाषा भारती। भारतस्य जनः यया भाषया वदन्ति सा भाषा भवति संस्कृतभाषा अथवा भारती नाम्ना प्रसिद्धा अस्ति। सुरभारती, अमरभारती, अमरवाणी, सुरवाणी, गिर्वाणवाणी, गिर्वाणी, देववाणी इत्युक्ते देवानां कथितभाषा भवति संस्कृतभाषा। अतः देववाणी नाम्ना अपि प्रसिद्धा अस्ति। देवभाषा, देवानां भाषा अस्ति संस्कृतभाषा, अतः देवभाषा नाम्ना अपि प्रसिद्धा अस्ति। संस्कृतवाक्, संस्कृतम् इत्युक्ते शुद्धं समुचितम् इति भवति एव। दैवीवाक् इत्यादिभिः नामभिः एव एषा भाषा प्रसिद्धा भवति। एतस्य प्रत्येकस्य शब्दस्य व्याख्यानं किमर्थं कृतवान्, कदाचित् प्रश्नः भवितुम् अर्हति। देवभाषा इत्युक्ते का भाषा इत्युक्ते देवानां प्रयुक्तभाषा एव भवति देवभाषा। दैवीवाक् इत्युक्ते किं भवति, देवानां द्वारा कथितभाषा दैवीवाक्। संस्कृतं नाम दैवीवाक् अन्याख्याता महर्षिभिः इति कवे दण्डिनः बहु प्रसिद्ध उक्ति। दण्डिनः परवर्ती एकम् उक्ति अस्ति संस्कृतविषये, संस्कृतं नाम, संस्कृत इत्युक्ते दैवीवाक्, देवानां वाणी, अन्याख्याता महर्षिभिः। एतत् कस्य उक्ति भवति, प्रसिद्ध महर्षि दण्डेः एव उक्ति अस्ति। दण्डिनः नाम कृतिविषये कदाचित् प्रश्नः भवितुम् अर्हति एव। दण्डिनः के कृतयः सन्ति भवन्तः वदन्तु, अहम् एतस्य उत्तरम् अन्ते वदामि। महर्षि दण्डिनः कः कः कृतयः सन्ति एव। संस्कृतभाषायाः महत्त्वं पश्यन्तु एकवारं। संस्कृतभाषा सर्वभारतीयभाषाणां जननी अस्ति, अत्र संशयः नास्ति। भारतीयभाषां यदि वयं पश्यामः, भारतीयभाषा द्विधा भवति, एकं भवति द्राविडभाषा, अन्यम् एकं भवति संस्कृतात् उत्पन्ना भाषा। इत्युक्ते संस्कृत उत्पन्ना भाषा इत्युक्ते ओडिया भाषा, हिंदी भाषा, इमे सर्वे भाषा, बंगाली भाषा, अहमिया भाषा, इमे सर्वे भाषाः संस्कृतभाषातः उत्पन्ना सन्ति। गुजराट भाषा, सर्वे भाषा, सर्वा भाषा। केचन द्राविडभाषा, यथा द्राविडप्रदेशीयभाषाः कर्नाटके कन्नड, मलयालम, तेलुगु, इमे भाषा केचन सन्ति। यः भाषाः संस्कृतभाषया भगिनी नाम्ना परिचिता भवन्ति। वेदाः, पुराणानि, धर्मशास्त्रादि ग्रन्थाः अपि संस्कृतभाषायाम् अपि सन्ति एव। संस्कृतभाषा साहित्यं, व्याकरण आदि सुसमृद्धं भवति। यदि पश्यामः चेत् अन्यभाषासाहित्यस्य यदि व्याकरणं, भाषासाहित्यम् इत्यादि पश्यामः चेत् तेषाम् अपेक्षया संस्कृतभाषा अत्यन्तं प्रसिद्धं भवति। यथा संस्कृतभाषायाः साहित्यं पश्यन्तु, रामायणं, महाभारतं साम्प्रतिकसमये केवलं भाषाद्वारा अनुदितः इति न, इतोपि वैदेशिकभाषाद्वारा अपि अनुदिताः सन्ति एव। अतः संस्कृतभाषा साहित्यम् अत्यन्तं महत्त्वपूर्णं भवति। संस्कृतव्याकरणम् अत्यन्तं महत्त्वपूर्णं भवति, पाणिनिव्याकरणम्। अतः कश्चन वैदेशिकवैज्ञानिकः वदति सङ्गणकयन्त्रस्य कृते संस्कृतभाषा अत्यन्त उपयोगी भाषा इति। परवर्ती समये अस्ति वैदिक आध्यात्मिकज्ञानादि अत्रापि निहितम् अस्ति। वैदिकज्ञानं भवतु अथवा नैतिकज्ञानम् अथवा आध्यात्मिकज्ञानम्, एतत् सर्वम् अपि अत्र निहितम् अस्ति।
वैदिक अस्माकं वैदिककार्यकलापाः भवन्ति, यथा जन्मतः मृत्युपर्यन्तं षोडशसंस्कारः अपि संस्कृतभाषया एव भवति एव। तद्वदेव आध्यात्मिकनिमित्तं भवन्तः मन्दिरं गच्छन्ति, प्रार्थनां कुर्वन्ति, एतत् सर्वम् अपि संस्कृतभाषया एव अस्ति। धर्म अर्थ काम मोक्षात्मक चतुर्विध पुरुषार्थ चतुष्टयम् अपि संस्कृतभाषायाम् एव निहितम् अस्ति। अतः संस्कृते एव भारतीय संस्कृति संपूर्णरूपेण निहितम् अस्ति। यदि वयं भारतीय संस्कृतिम् इच्छामः, तदर्थम् अस्माकं संस्कृतं नित्यान्तम् आवश्यकम्। पश्यन्तु, भारते इदानीं किम् अस्ति? योगम् अस्ति। योगस्य महत्त्वं केवलं भारते इति न, समग्र विश्वे अस्ति, किन्तु योगं संस्कृतभाषया एव अस्ति। सम्प्रति अहं पश्यामि, भिन्न विश्वविद्यालयेषु, आधुनिकविश्वविद्यालयेषु ज्योतिषम् इति विषयं छात्राः पठितुम् इच्छन्ति। अतः तत्र ज्योतिषम् इति विभागं ते न स्थापयन्ति। ज्योतिष इति स्थाने ते आस्ट्रोलॉजी इति विभागं स्थापयन्ति। तत्र छात्राः गत्वा ज्योतिषं पठन्ति। तद्वदेव वास्तुकला इति संस्कृतस्य कश्चन भागः अस्ति। भारतस्य संस्कृतिः अस्ति वास्तुकला, मन्दिरनिर्माणशैली अथवा गृहनिर्माणशैली कीदृशी भवेत्, एतत् सर्वम् अपि वास्तुकला संस्कृते निहितम् अस्ति। किन्तु इदानीम् आधुनिकविश्वविद्यालयेषु तद् आर्किटेक्चर् इति नाम्ना प्रसिद्धम् अस्ति। तत्र छात्राः अधिकं पठन्ति, इंजीनियर् विद्यालयेषु अधिकं पठन्ति, किन्तु संस्कृते एतत् सर्वं निहितम् अस्ति। आयुर्वेदः इति अस्ति संस्कृते। इदानीं सर्वकारः एतस्य विषये चिन्तनं करोति। आयुर्वेदः अपि संस्कृते अस्ति एव। अतः चतुष्षष्टिकला अपि संस्कृते निहितम् अस्ति। पुनश्च संस्कृतभाषया आवश्यकता उत्तमचरित्रनिर्माणाय अपि आवश्यकं भवति। तदर्थं श्लोकाः अपि प्रसिद्धाः सन्ति। मातृवत् परदारेषु लोष्टवत् परद्रव्येषु। इत्युक्ते उत्तमचरित्रनिर्माणार्थम् अपि परदार इत्युक्ते अन्य स्त्रीं यदा एकः बालकः संस्कृतछात्रः पश्यति, तदा सः मातावत् एव पश्यति। अपरस्य धनं यदि पश्यति चेत् तत् धनं लोष्टवत् इत्युक्ते पस्थरखण्डवत् अस्ति इति सः चिन्तयति। संस्कृतम् एका वैज्ञानिका भाषा अस्ति। अतः तस्मिन् विषये ऋग्भिक्स् महोदय वदति, संगणकाय एषा भाषा उत्तमा भाषा इति। संस्कृतभाषा संगणकाय इत्युक्ते 1986 तमवर्षे एव मन्ये प्रायः वदति सः ऋग्भिक्स् महोदय, संगणकाय उत्तमभाषा भवति संस्कृतं। यतोहि पश्यन्तु, सङ्गणके यदा टॉकिंग कंप्यूटर विषये ते चिन्तितवन्तः, ते दृष्टवन्तः, अन्यभाषा मध्ये तथा कौशलं नास्ति। यदि वयं PUT पुट् वदामः, तत्र CUT कट् भवति। अतः सङ्गणकं तथा नेतुं न पारयति। नो इत्युक्ते KNOW भवति, NO भवति। अतः सङ्गणक तस्मिन् समये तथा समस्यां स अनुभूतवान्। किन्तु परवर्ती समये ऋग्भिक्स् महोदय दृष्टवान्, समग्र विश्वे एका एव भाषा अस्ति, सा भवति संस्कृतभाषा। संस्कृतभाषा यद् वयं वदामः तदेव तत्र उच्चारणं भवति, तदेव तत्र उल्लिखितं भवति। अतः वैज्ञानिकभाषारूपेण अपि संस्कृतं ते स्वीकृतवन्तः एव। परवर्ती समये इतोपि केचन वैदेशिकाः संस्कृतभाषया प्रचारप्रसारक्षेत्रे कार्यं कृतवन्तः। यथा मार्क्स् मुलर् महोदयः 1857 तमे वर्षे ऋग्वेदस्य अनुवादं कृतवान् एव। ऋग्वेदस्य अनुवादं कः करोति? मार्क्स् मुलर् महोदय 1857 तमे वर्षे एव करोति। परवर्ती समये भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृति तथा। एतद् वाक्यं केन उक्तं? विल्सन् महोदय वदति एव, भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृति तथा इति वाक्यं वदति एव। परवर्ती समय अस्ति 1785 मिते वर्षे गीतायाः आङ्ग्ल अनुवादं करोति चार्ल्स् विल्किन्स् महोदय। 1785 तमे वर्षे श्रीमद्भगवद्गीतायाः अनुवादं करोति चार्ल्स् विल्किन्स् महोदय एव। चार्ल्स् विल्किन्स् महोदय 1785 मिते वर्षे श्रीमद्भगवद्गीतायाः आङ्ग्ल अनुवादम्, इत्युक्ते आङ्ग्लजनानां कृते संस्कृतम् आवश्यकम् अथवा श्रीमद्भगवद्गीता आवश्यकं, तदर्थं ते चार्ल्स् विल्किन्स् महोदय एव श्रीमद्भगवद्गीतायाः अनुवादं करोति। पुनश्च मनु यद् भवन्तः जानन्ति, मनुश्रुतेः रचनाकारः भवति मनु वदति एव, एतद्देश प्रसूतस्य सकाशत् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षरन् पृथिव्याः सर्वमानवाः इति। एतद् भवति मनुवचनं भवति एव। पुनश्च लण्डन् मध्ये अपि सेण्ट् जेम्स् विद्यालये प्राथमिककक्षातः अपि निबन्धविषयत्वेन संस्कृतं पठनीयं।
अनिवार्यविषयं तत्र अस्ति। लण्डन् मध्ये सेण्ट् जेसफ् इति विद्यालयः अस्ति। तत्र छात्राणां मानसिकस्तरस्य विकासार्थं, छात्राणां बौद्धिकस्तरस्य विकासार्थं, नैतिकस्तरस्य विकासार्थं तत्र अनिवार्यविषयत्वेन ते संस्कृतमेव पाठयन्ति एव। संस्कृतं पुनश्च केचन महत्त्वपूर्णबिन्दवः सन्ति। संस्कृतम् अस्माकं प्राचीनभाषा अस्ति, अत्र संशयः नास्ति। संस्कृतम् एका नाम सांस्कृतिकभाषा अस्ति। यथा अत्र उदारचरितानां तु वसुधैव कुटुम्बकम् एतादृशी महत्त्वपूर्णवाक्यानि सन्ति। सर्वे भवन्तु सुखिनः इति सर्वेषाम् उन्नत्यार्थमपि सर्वेषां मङ्गलार्थमपि एतादृशानि वाक्यानि सन्ति। एतादृशानि वाक्यानि अन्यभाषासु अपि न सन्ति एव। उदारचरितानां तु वसुधैव कुटुम्बकम् एतत् सम्पूर्णम् अहं वदामि। अयं निजो परो वेति गणानां लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। कदाचित् प्रश्नः भवितुम् अर्हति एव, राष्ट्रीय एकतायाः भाषा इति अस्ति इति कथं वयं वक्तुं शक्नुमः इत्युक्ते, यदि भवन्तः पश्यन्ति एकात्मता स्तोत्रं तत्र उल्लिखितम् अस्ति। अयोध्या मथुरा माया काशी काञ्ची अवन्तिका वैशाली द्वारिका धेया पूरी तक्षशिला गया प्रयाग पाटलीपुत्रं विजयानगरं महत् इंद्रप्रस्थं सोमनाथ तथा मृतोशरप्रियम्। इत्युक्ते एक राष्ट्रम् एकस्मिन् सूत्रे यदि बन्धनं कश्चन करोति अथवा काचित् भाषा करोति, सा भाषा भवति संस्कृतभाषा। संस्कृते एव एतादृशानि चिन्तनानि सन्ति। एकात्मता स्तोत्रं भवन्तः पश्यन्तु, तत्र अयोध्यातः आरभ्य अमृतसरपर्यन्तं सम्पूर्णं भारतवर्षम् इति तत्र वदति एव। अतः राष्ट्र एकं राष्ट्र अस्ति, अत्र एका भाषा भवेत्, राष्ट्रे सर्वे राष्ट्रस्य उन्नतिं चिन्तनं कुर्वन्तु इति राष्ट्र एकतायाः भाषा अपि भवति संस्कृतभाषा। साम्प्रतिकसमये केचन प्रश्नाः सन्ति, एकवारं पश्यन्तु, उत्तराणि अपि वदन्तु। मनोवचनम् अस्ति, एतद्देशप्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षरेन् पृथिव्यः सर्वमानवाः। अनेन संस्कृतं कीदृशी भाषा इति वयं जानीमः। कदाचित् भवन्तः चिन्तयन्ति एतत् सर्वं तु अत्यन्तं सरलमस्ति, तथापि किमर्थम् अत्र पृच्छन्ति इति अवश्यं वदन्तु। प्राचीनतमभाषा इति, सांस्कृतिकभाषा इति, राष्ट्रीय एकतायाः भाषा अथवा किमपि न। सम्यक् उत्तरं ये जानाति स वक्तुम् अर्हति एव। एतद्देशप्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षरेन् पृथिव्यः सर्वमानवाः। अनेन संस्कृतम् एका कीदृशी भाषा इति वयं ज्ञातुं पारयामः। संस्कृतम् एका प्राचीनतमा भाषा न भवितुम् अर्हति, यतोहि मनुसमये अस्ति, अतः प्राचीनतम इति वक्तुं शक्नुमः एव, चिन्ता नास्ति एव। किमपि न भवितुम् अर्हति। सांस्कृतिकभाषा, अत्र संस्कृतिविषये दर्शयति वा अथवा पुनश्च अस्ति राष्ट्रीय एकतायाः भाषा, राष्ट्रम् एकस्मिन् सूत्रे बन्धनं कर्तुम् अत्र दर्शयति वा। किं सम्यक् उत्तरं भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति एव। सम्यक् रूपेण यदि पश्यामः चेत् तत्र गूढत्वेन यदि भवन्तः पश्यन्ति, अत्र सांस्कृतिकभाषा इति मनो एतद् वचनं भवति। एतद्देशप्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षरन् पृथिव्याः सर्वमानवः। अनेन वयं संस्कृतम् एका सांस्कृतिकभाषा अस्ति। सर्व नाम विश्वस्य अन्य संस्कृति अपि संस्कृतभाषातः एव नाम उत्पन्नः अस्ति, अथवा अन्य संस्कृति अपि संस्कृतभाषा अथवा अन्य संस्कृतयः अपि संस्कृतभाषातः अथवा भारतीयसंस्कृतितः विकसिता इति वक्तुं शक्नुमः एव। परवर्ती अस्ति, संस्कृतं नाम दैवीवाक् अन्वख्याता महर्षिभिः इति कस्य बहु प्रसिद्धा उक्ति। आचार्य दण्डी, प्लाटो, चम्स्की, स्वीट्। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। संस्कृतं नाम दैवीवाक् अन्वख्याता महर्षिभिः इति कस्य बहु प्रसिद्धा उक्ति। समीचीनं विकल्पमत्र भवति आचार्य दण्डी इति। आचार्य दण्डी एव, दण्डेः एव उक्ति अस्ति एव, संस्कृतं नाम दैवीवाक् अन्वख्याता महर्षिभिः इति। इतोपि एकं प्रश्नं भवितुम् अर्हति एव, नाम आचार्यदण्डे के कृतयः सन्ति इति। आचार्यदण्डे अहं पूर्वमेव पृष्टवान्, आचार्यदण्डे नाम के कृतयः सन्ति इति विषये समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। आचार्यदण्डे किं कृतयः सन्ति इति पश्यामः चेत् आचार्यदण्डे दशकुमारचरितम् इति एका कृतिः अस्ति। काव्यप्रकाश इति अपि तत्र तस्य अन्यम् एकं कृतिः अस्ति। इतोपि तस्य अन्य कृतिः का अस्ति तद् भवन्तः कामेण्ट् बाक्स् मध्ये वदन्तु एव। अग्रे पश्यामः परवर्ती प्रश्नं प्रति। कृतित्रयं दण्डिनः अस्ति एव। निम्नोक्तेषु का उक्ति चरित्रनिर्माणाय सहायका भवति। अथवा काश्चन उक्तयः सन्ति, तेषु चरित्रनिर्माणाय का उक्ति समीचीनम् अस्ति। विद्या ददाति विनयं, वसुधैव कुटुम्बकं, मातृवत् परदारेषु उपयुक्तं सर्वम्।
अत्र पश्यामः चेत् समीचीनं विकल्पः भवति एव। चरित्रनिर्माणाय चरित्रसम्पर्कीय सुभाषितं किम् अस्ति? मातृवत् परदारेषु परद्रव्येषु लोष्ठवत्। इत्युक्ते मातृवत् परदारेषु अन्यस्य नाम पत्नीं मातावत् पश्यति। एतादृशानि वाक्यानि संस्कृते एव अस्ति एव। अन्यस्य द्रव्यं लोष्ठवत् एव पश्यति। एतद् भवति अत्र समीचीनम् उत्तरं। विद्या ददाति विनयं विनयात् याति पात्रताम्। एतत् श्लोकं कीदृशमस्ति इत्युक्ते एतत् ज्ञानात्मकम् अस्ति एव। ज्ञानं ददाति। वसुधैव कुटुम्बकं पूर्णं सुभाषितं वदामि। अयं निजो परो वेति गणनां लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। वसुधैव कुटुम्बकम् इति भावना कीदृश कुत्र सहायिका भवति इत्युक्ते वसुधैव कुटुम्बकम् इति भावना अथवा वसुधैव कुटुम्बकम् इति सुभाषितं राष्ट्र एकतायाः प्रतीकं दर्शयति इति वक्तुं शक्नुमः एव। अत्र चरित्रनिर्माणसम्पर्के प्रश्नः आसीत्। अतः चरित्रनिर्माणाय उत्तमं का अस्ति इत्युक्ते चरित्रनिर्माणाय समीचीनं भवति मातृवत् परदारेषु लोष्ठवत् परद्रव्येषु। एतदेव भवति एव। तद्वदेव अग्रे पश्यामः। सम्पूर्णं यदि वयं सुभाषितं पश्यामः तत्र भवति मातृवत् परद्रव्येषु मातृवत् परदारेषु परद्रव्येषु लोष्ठवत् आत्मवत् सर्वभूतानि य पश्यति स पंडितः। इत्युक्ते अत्र सुभाषितस्य अर्थं भवति यः जनः अन्यस्य पत्नीं मातावत् पश्यति पुनश्च अन्यस्य धनम् अपरस्य धनं सः मूर्तिकावत् पश्यति सः जनः एव संसारे विद्वान् इति भवति एव। परवर्ति प्रश्नं प्रति गच्छामः। प्राक् संस्कृतपठनस्य मुख्यं लक्ष्यं किम् आसीत्? पूर्वस्मिन् समये संस्कृतपाठनस्य पठनस्य मुख्यं लक्ष्यं किम् आसीत्? धनोपार्जनं, मोक्षप्राप्ति, पुरुषार्थचतुष्टयम् उपरोक्त सर्वं। पश्यामः चेत् अत्र समीचीनं विकल्पं भवति पुरुषार्थचतुष्टयं। पुरुषार्थचतुष्टयमेव अस्माकं पूर्वमेव अस्माकं लक्ष्यम् आसीत् एव पुरुषार्थचतुष्टयं प्राप्ति इति। अन्यं धनोपार्जनम् इति इदानीन्तनजनानाम् एव मुख्यं लक्ष्यम् अस्ति। यद् संस्कृतं वयं पठामः अग्रिमदिवसे वयम् अधिकं धनम् उपार्जनं कुर्मः इति। धर्म अर्थ काम मोक्ष एतत् पुरुषार्थचतुष्टयम् एव पूर्वमेव संस्कृतपठनस्य मुख्यं लक्ष्यम् आसीत्। मोक्षप्राप्ति इति अपि नासीत्। मोक्षप्राप्ति अपि तत्र पुरुषार्थचतुष्टये योजितः भवति। इत्युक्ते धर्म अर्थ काम मोक्ष एते चत्वारः एव पुरुषार्थचतुष्टये भवति। डेस् मुख्यं साधनभाषा अस्ति। भावग्रहणे विषयग्रहणे भाव अभिव्यक्ते किमपि न। डेस् मुख्य साधनं भाषा। अत्र समीचीनम् उत्तरं यदि पश्यामः चेत् भाव अभिव्यक्ते इत्युक्ते भावं प्रकटनार्थं मुख्यभाषा भवति, मुख्यं साधनं भवति भाषा एव। परवर्ती प्रश्नं प्रति गच्छामः। सर्वासां भारतीयभाषाणां जननी का? अत्यन्त सरलः प्रश्नः अस्ति। संस्कृतमेव। व्यक्तित्वविकासाय भाषा सहायकी भवति। भवान् भवति कियत् समर्थनं करोति? पूर्णसहमतं, सामान्यं, असहमतं वक्तुं न शक्नोमि। व्यक्तित्वविकासार्थं भाषा सहायकी भवति, अत्र संशयः न भवेत्। अतः पूर्णसहमतः इति वक्तुं शक्नुमः एव। परवर्ती प्रश्नः अस्ति ध्वन्यात्मकशब्दै विचाराणां प्रकटीकरणं भाषा इति कस्य उक्ति? ध्वन्यात्मकशब्दै ध्वनिद्वारा अस्माकं विचाराणां प्रकटीकरणम् एव भाषा इति एतत् कस्य उक्तिः अस्ति इति अत्र प्रश्नं करोति एव। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति एव। ध्वन्यात्मकशब्दै भावानां विचाराणां प्रकटीकरणम् एतत् उक्तिः भवति एव स्वीट् महोदयस्य एव। स्वीट् महोदयस्य उक्तिः भवति ध्वन्यात्मकशब्दै विचारणम् अभिव्यक्ति कस्य उक्ति? स्वीट् महोदयस्य। परवर्ती प्रश्नं प्रति गच्छामः। संगणकाय संस्कृतम् उपयुक्ता भाषा इति केन उक्तं? लॉर्ड मेकाले महोदय, रिक् ब्रिग्स् महोदय, जॉर्ज राल्टन् महोदय, कोऽपि न। समीचीनम् उत्तरम् अत्र भवन्तः वक्तुम् अर्हन्ति एव। संगणकाय संस्कृतम् उपयुक्ता भाषा इति रिक् ब्रिग्स् महोदय वदति 1986 तमवर्षे वदति एव। परवर्ती प्रश्नं प्रति गच्छामः। कः ऋग्वेदस्य अनुवादम् आङ्ग्लभाषया कृतवान्? अत्र प्रश्नः अस्ति ऋग्वेदस्य कः अनुवादकः अथवा ऋग्वेदस्य कः अनुवादकः यः अनुदितवान् एव? मार्क्स् मुलर्, विल्सन् चर्चिल्, चार्ल्स् विल्सन्, कोऽपि न। समीचीनम् उत्तरं यः जानाति वक्तुम् अर्हति एव। एतेषु कः ऋग्वेदस्य अनुवादकारकः अस्ति इति? समीचीनम् उत्तरं यदि वयम् अत्र पश्यामः अत्र समीचीनम् उत्तरं भवति मार्क्स् मुलर् महोदय एव 1857 तमवर्षे एव ऋग्वेदस्य एव अनुवादं करोति एव।
परवर्ती वाक्यमस्ति भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा एतद् वाक्यं केन उक्तम् आचार्य दण्डिः अथवा प्लाटो चम्स्की विल्सन् अत्र पश्यामः चेत् विल्सन् महोदय वदति भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा एतद् वाक्यं वदति एव। मित्राणि एतद् अद्यतनसत्रमासीत् यत्र वयं चर्चां कृतवन्तः संस्कृतभाषायाः महत्त्वं भाषा पुनश्च संस्कृतभाषायाः महत्त्वं उद्देश्यं विषये अग्रे इतोपि वयं चर्चां कुर्मः। तावत्पर्यन्तं विरमामि मित्राणि। जयतु भारतं वदतु संस्कृतं वन्दे मातरम्। यदि कक्षासम्पर्कीय कापि समस्या भवति चेत् मां व्यक्तिगतरूपेण अथवा कामेण्ट् बाक्स् मध्ये प्रष्टुम् अर्हन्ति। नमस्कारः, शुभरात्रि।